गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः चतुरशीत्युत्तर अष्टादशशततमवर्षस्य सेप्टेम्बर् मासस्य सप्तमः दिनाङ्कः भाद्रपदशुक्लद्वितीया भानुवासरः दक्षिणेश्वरे बाबुराममास्तरादिभिः साकम् प्रातः एकादशवादनसमये परमहंसः दक्षिणेश्वरे स्वप्रकोष्ठे उपविष्टवान् अस्ति सः इतोपि मध्याह्नभोजनं न कृतवान् अस्ति अद्य अत्र श्यामदासस्य कीर्तनम् आयोजितमस्ति बाबुरामः मास्टरः मनमोहनः भवनाथः किशोरिः चुनिलालः हरिपदः मुख्योपाध्यायसोदरौ रामः सुरेन्द्रः तारकः निरञ्जनः इतोपि कतिपयभक्ताः च आगताः सन्ति लाटुः हरीशः हाजरा च परमहंसेन सह एव सन्ति मास्टरः श्रीरामकृष्णं नमस्कृतवान् तदा परमहंसः तं नरेन्द्रः कुत्र सः न आगच्छति वा इति पृष्टवान् मास्टरः सः आगन्तुं न शक्तवान् इति अवदत् कश्चन ब्राह्मणभक्तः एकस्मात् पुस्तकात् रामप्रसादस्य गीतानि परमहंसाय पठन्नस्ति इदानीं सः हेमातः वसनम् धर इत्येतद्गीतं पठन्नस्ति परमहंसः सहसा स्थगय एतादृशानि निष्प्रयोजकगीतानि मा पठ भक्तिगीतानि पठ इति अवदत् सः ब्राह्मणः पठन्नस्ति को वा जानाति काली कीदृशीति श्रीरामकृष्णः मास्टरम् ह्यः अधरसेनस्य गृहे भावावस्थायां एकस्मिन् पार्श्वे एव अधिकं भारं स्थापयित्वा बहुकालं स्थितवान् आसम् अतः पादे वेदना अस्ति अतः इतः परं भक्तानां गृहगमनसमये बाबुरामं नयामि इति अस्मि सः

एतादृशगीतानि बाबुलैः गीयन्ते तैः अपरविधगीतानि अपि गीयन्ते हे परिव्राजकभिक्षापात्रपाणे भो तव भावम् pasyani, nyanyi terbaru, pempes.